नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां स्वागतम्। वयं तृतीया विभक्तेः अभ्यासं कृतवन्तः। इदानीं कानिचन वाक्यानि वदामः। अहं वाक्यं वदामि, भवन्तः तत्र तृतीया विभक्तिं योजयन्तु। रामः सुधाखण्डः लिखति, रामः सुधाखण्डेन लिखति, एवं तत्र तृतीया विभक्तिं योजयन्तु। सः बाणः ताडयति, बाणेन ताडयति। वर्णकारः कूर्चः लिखति, वर्णकारः कूर्चेन लिखति। सुरेशः कुञ्चिका उद्घाटयति, सुरेशः कुञ्चिकेन उद्घाटयति। नन सः कुञ्चिकया उद्घाटयति, वदन्तु। सः कुञ्चिकया उद्घाटयति। माता कलशः आनयति, माता कलशः आनयति। जनाः वाहनं गच्छन्ति, जनाः वाहनेन गच्छन्ति। एषः अंकनी लिखति, एषः अंकन्या लिखति। भवन्तः चमसेन किं किं कुर्वन्ति, भवती वदतु। अहं चमसेन अन्नं खादामि। उत्तमम्। अहं चमसेन शर्करं खादामि। अहं चमसेन मधुरं खादामि। अहं चमसेन औषधं पिबामि। छुरिकया किं किं कुर्वन्ति। अहं छुरिकया फलं कर्तयामि। अहं छुरिकया मालां कर्तयामि। अहं छुरिकया शाखं कर्तयामि। अहं छुरिकया कागदं कर्तयामि। अहं छुरिकया सस्यं कर्तयामि। छुरिकया अहं छुरिकया सस्यं कर्तयामि। गुडेन किं किं कुर्वन्ति। गुडेन पायसं कुर्वन्ति। अहं गुडेन मिष्टान्नं करोमि। पुनः वदतु। अहं गुडेन मिष्टान्नं करोमि। गुडेन औषधं कुर्वन्ति। भवान् कथं विद्यालयं गच्छति। अहं द्विचक्रिकया विद्यालयं गच्छामि। भवान् कथं गच्छति। अहं त्रिचक्रिकया विद्यालयं गच्छामि। अहं नौकया गच्छामि। अहं विमानया गच्छामि। विमानया शालां विमानेन शालां गच्छामि। अहं कर्णाभ्यां शृणोमि। अहं नेत्राभ्यां पश्यामि। अहं पादाभ्यां चलामि। अहं हस्ताभ्यां कार्यं करोमि। भवान् कर्णाभ्यां किं करोति। अहं कर्णाभ्यां सङ्गीतं शृणोमि। भवान् किं करोति। अहं कर्णाभ्यां वेदं शृणोमि। भवान् किं करोति। अहं कर्णाभ्यां वेदघोषं शृणोमि। भवान् नेत्राभ्यां किं पश्यति। अहं नेत्राभ्यां फलं पश्यामि। अहं नेत्राभ्यां वृक्षं पश्यामि। अहं नेत्राभ्यां चित्रं पश्यामि। अहं हस्ताभ्यां कार्यं करोमि। अहम् अन्तः आगच्छामि वा। किमर्थं विलम्बेन आगतवान्। पादाभ्यां आगतवान्, अतः विलम्बः जातः। अस्तु, उपविशतु। अहं सन्तोषेण पाठं पठामि, भवन्तः सन्तोषेण पाठं पठन्ति वा। अहम् आनन्देन सम्भाषणं करोमि, भवन्तः आनन्देन सम्भाषणं कुर्वन्ति वा। अस्तु, आनन्देन सम्भाषणं कुर्मः। पिता प्रीत्या पुत्रीं पालयति, माता सहनया पुत्रं पोषयति, भक्तः भक्त्या देवं नमति, कृषकः कष्टेन कार्यं करोति, एवं
संतोषः संतोषेण आनन्दः आनन्देन कष्टं कष्टेन सुखं सुखेन प्रीतिः प्रीत्या दया दया दयया दया दयया करुणा करुणया संतोषः संतोषेण इदानीं एतेषां शब्दानां उपयोगं कृत्वा वाक्यं रचयन्तु भवती वदतु अहं संतोषेण गृहं गच्छामि संतोषेण अहं संतोषेण गृहं गच्छामि अहं आनन्देन निद्रां करोमि अहं भयेन वनं गच्छामि अहं उत्साहेन गीतं गायामि अहं क्लेशेन गणितं करोमि अहं कष्टेन पाठं पठामि अहं दुःखेन वैद्यालयं गच्छामि अहं संतोषेण क्रीडामि संतोषेण क्रीडामि अहं संतोषेण क्रीडामि अहं भक्त्या प्रार्थयामि उत्तमं अहं उत्साहेन भोजनं करोमि अहं श्रद्धया संगीताभ्यासं करोमि अहं सुखेन दूरदर्शनं पश्यामि अहं उत्साहेन कलहं करोमि कलहं करोति अहं भक्त्या दीपं नमामि जिनाथ उत्तिष्ठतु गच्छतु अनंत उत्तिष्ठतु भवान मंजुनाथेन सह गच्छतु अनंतः केन सह गतवान अनंतः मंजुनाथेन सह गतवान आगच्छतु अनंत मंजुनाथेन सह आगतवान अनंतः केन सह आगतवान अनंतः मंजुनाथेन सह आगतवान नित्यानंदः जीवोत्तमेन सह संभाषणं करोति नित्यानंदः केन सह संभाषणं करोति नित्यानंदः जीवोत्तमेन सह संभाषणं करोति भवान केन सह संभाषणं करोति अहं श्रीकांतेन सह संभाषणं करोमि भवान केन सह आगतवान अहं मंजुनाथेन सह आगतवान उत्तमं अश्विनी शिल्पया सह संभाषणं करोति उत्तिष्ठतु आप्ता अंशया सह नृत्याभ्यासं करोति उत्तिष्ठतु अहल्या दीपिकया सह चित्रमन्दिरं गच्छति उत्तिष्ठतु मिथिला अश्विन्या सह क्रीडति उत्तिष्ठतु उत्तिष्ठतु अंशा दीप्त्या सह नगरं गच्छति मंजुनाथः मंजुनाथेन सह गोविन्दः गोविन्देन सह अनन्तः अनन्तेन सह सागरः सागरेण सह आकाशः आकाशेन सह अंकितः अंकितेन सह नित्यानन्दः नित्यानन्देन सह रमेशः रमेशेन सह दिनेशः दिनेशेन सह बालकः बालकेन सह शिल्पा शिल्पया सह मिथिला मिथिलया सह मधुरा मधुरया सह माला मालाया सह शांतला शांतलया सह रमा रमया सह मिथिला मिथिलया सह आप्ता आप्त्या सह नंदिनी नंदिन्या सह अश्विनी अश्विन्या सह भास्करी भास्करया सह पार्वती पार्वत्या सह इदानीं वयं एकं अभ्यासं कुर्मः फलके शब्दत्रयं लिखितम् अस्ति एतेषां शब्दानां उपयोगं कृत्वा वाक्यं रचयामः यथा लक्ष्मणः रामः वनं लक्ष्मणः रामेण सह वनं गतवान् तथा एव रविः मित्रं नगरम् रविः मित्रेण सह नगरं गतवान् गोपालः शिवः संभाषणम् गोपालः शिवेन सह संभाषणं कृतवान् गोविन्दः सखी चर्चा
गोविन्दः सत्या सह चर्चां कृतवान्। माता पुत्री बन्धुगृहम्। माता पुत्र्या सह बन्धुगृहं गतवती। गतवती माता पुत्र्या सह बन्धुगृहं गतवती। वदन्तु। माता पुत्र्या सह बन्धुगृहं गतवती। सः रमेशः कलहः। सः रमेशेन सह कलहं कृतवान्। लता सुमा कार्यम्। लता सुमया सह कार्यं कृतवती। केशवः सुरेशः भोजनम्। केशवः सुरेशेन सह भोजनं कृतवान्। रोगी वैद्यः चिकित्सालयः। रोगी वैद्येन सह चिकित्सालयं गतवान्। मालिनी शारदा शाला। मालिनी शारदया सह शालां गतवती। हेमा पार्वती पाठः। हेमा पार्वतीया सह पाठं पठितवती। हेमा पार्वत्या सह पाठं पठितवती। हेमा पार्वत्या सह पाठं पठितवती। उत्तमम्। अहम् इदानीं शब्दान् वदामि, भवन्तः सह इति उपयुज्य वाक्यानि रचयन्तु। गोविन्दः माधवः अभ्यासं करोति। गोविन्दः माधवेन सह अभ्यासं करोति। उत्तमम्। अहं मित्रं सम्भाषणं करोमि। अहं मित्रेण सह सम्भाषणं करोमि। केशवः अरुणः कलहं करोति। केशवः अरुणेन सह कलहं करोति। शेखरः सुदर्शनः क्रीडति। शेखरः सुदर्शनेन सह क्रीडति। उत्तमम्। सौरभा सुमना विहारं करोति। सौरभा सुमनेन सह विहारं करोति। सौरभा सुमनया सह विहारं करोति। सौरभा सुमनया सह विहारं करोति। मधुरा शोभा पाठं पठति। मधुरा शोभया सह पाठं पठति। गीता सीमा श्लोकं वदति। गीता सीमया सह श्लोकं वदति। निरुपमा पूर्णिमा पाकं करोति। निरुपमा पूर्णिमया सह पाकं करोति। राधिका सरोजा गीतं गायति। राधिका सरोजया सह गीतं गायति। माला अनुजा आपणं गच्छति। माला अनुजया सह आपणं गच्छति। न विना दीपः न ज्वलति। तैलेन विना दीपः न ज्वलति। आहारेण विना जीवनं कष्टम्। जलेन विना मीनाः न जीवन्ति। इदानीं विना इति शब्दप्रयोगं कृत्वा एकैकं वाक्यं वदन्ति वा? भवती वदतु। जलेन विना जीवनम् अशक्यम्। जलेन विना जीवनं कष्टम्। मित्रेण विना अहं जीवितुं न इच्छामि। धनेन विना जीवनं कष्टम्। संगीतेन विना अहं न जीवामि। अहम् उपनेत्रेण विना न पश्यामि। उत्तमम्। यदा अन्धकारः भवति तदा दीपं ज्वालयामः। यदा तदा यदा अन्धकारः भवति तदा दीपं ज्वालयामः। यदा बुभुक्षा भवति तदा भोजनं कुर्मः। यदा अनारोग्यं भवति तदा चिकित्सालयं गच्छामः। यदा परीक्षा अस्ति तदा पठन्ति। यदा विरामः भवति तदा प्रवासं गच्छन्ति। यदा तदा
अहम् वाक्यद्वयं वदामि, भवन्तः यदा तदा योजयित्वा वदन्तु। विद्युत् गच्छति, सिक्थवर्तिकां ज्वालयन्ति। यदा विद्युत् गच्छति, तदा सिक्थवर्तिकां ज्वालयन्ति। सूर्योदयः भवति, कमलं विकसति। यदा सूर्योदयः भवति, तदा कमलं विकसति। पिपासा भवति, जलं पिबतु। यदा पिपासा भवति, तदा जलं पिबतु। पूजा भवति, घंटानादं कुर्वन्ति। यदा पूजा भवति, तदा घंटानादं कुर्वन्ति। वृष्टिः भवति, बीजं वपन्ति। यदा वृष्टिः भवति, तदा बीजं वपन्ति। यदा वृष्टिः भवति, तदा बीजं वपन्ति। यदा वृष्टिः भवति, तदा बीजं वपन्ति। सखी मिलति, संभाषणं करोमि। यदा सखी मिलति, तदा संभाषणं करोमि। परीक्षा समाप्यते, संतोषः भवति। यदा परीक्षा समाप्यते, तदा संतोषः भवति। इदानीं यदा तदा उपयुज्य वाक्यानि रचयन्तु। भवती वदतु। यदा वृष्टिः भवति, तदा सस्यानि वर्धन्ते। यदा रात्रिः भवति, तदा अहं निद्रां करोमि। उत्तमम्। यदा इच्छा भवति, तदा अहं खादामि। यदा कार्यक्रमः भवति, तदा नाट्यं करोमि। समीचीनम्। यदा संस्कृतं शृणोमि, तदा आनन्दः भवति। बहु उत्तमम्। यदा मम सखी पाठं पठति, तदा अहमपि पठामि। यदा सायङ्कालः भवति, तदा अहं पूजां करोमि। यदा दुःखं भवति, तदा अहं निद्रां करोमि। यदा खेदः भवति, तदा नृत्यं करोमि। यदा सूर्योदयः भवति, तदा अहम् उत्तिष्ठामि। यदा शनिवासरः भवति, तदा अहं देवालयं गच्छामि। यदा धनं न भवति, तदा जीवनं कष्टम्। यदा मनुष्यं कष्टम् आप्नोति, तदा सः दैवं स्मरति। यदा मनुष्यस्य कष्टं भवति, तदा सः दैवं स्मरति। यदा कार्यक्रमः भवति, तदा अहं गायामि। यदा सूर्यास्तं भवति, तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति, तदा दीपं ज्वालयन्ति। यदा सूर्यास्तः भवति, तदा दीपं ज्वालयन्ति। यदा दुःखः भवति, तदा रोदनं करोमि। यदा दुःखं भवति, तदा रोदनं करोमि। यदा दुःखं भवति, तदा रोदनं करोमि। यदा सायंकाले भवति, तदा अहं क्रीडामि। यदा सायंकालः भवति, तदा क्रीडामि। यदा सायंकालः भवति, तदा अहं क्रीडामि। अहम् इदानीम् एकां कथां वदामि। सर्वे सावधानेन शृण्वन्तु। रामपुरे सुब्रह्मण्यशास्त्री इति कश्चन गृहस्थः आसीत्। तस्य पत्नी शान्ता। तौ द्वौ अपि सर्वदा गृहे कलहं कुरुतः स्म। एतेन पार्श्वगृहस्थाः सर्वे बहु कष्टम् अनुभवन्ति स्म। एकदा तं ग्रामं कश्चन योगीश्वरः आगतवान्। सः सिद्धिं प्राप्तवान् इति वार्ता सर्वत्र प्रसृता। तदा शान्ता तत्र गत्वा योगीश्वरं दृष्टवती। सा वदति, भोः महात्मन्, अस्माकं गृहे सर्वदा कोलाहलः भवति। एतेन अहं बहु कष्टम् अनुभवामि। पार्श्वे सर्वे जनाः माम् उपहसन्ति। अतः एतस्य निवारणं कृपया वदतु इति। तदा योगीश्वरः नेत्रे निमील्य किञ्चित् कालम् उपविष्टवान्। अनन्तरम् उक्तवान्, भद्रे, चिन्तां न करोतु, एतस्य परिहारम् अहं वदामि। अहं भवत्यै दिव्यं जलं ददामि। भवती गृहं गत्वा एतद् जलं पत्युः आगमनात् पूर्वं
मुखे स्थापयित्वा उपविशतु। अनन्तरं योगीश्वरः जलं दत्तवान्। शांता गृहं गतवती। पत्युः आगमनात् पूर्वं जलं मुखे स्थापयित्वा उपविष्टवती। सायंकाले सुब्रह्मण्यः सर्वाणि कार्याणि समाप्य गृहं आगतवान्। यदा गृहं आगतवान् तदा शांता तस्मै पानीयं दत्तवती। पानीयं पीत्वा सः कोपेन उक्तवान्, एतत् किं पानीयं वा, एतत् पातुमेव न शक्यते। अनन्तरं सः बहिः गतवान्, उपविष्टवान्। यद्यपि शान्तायाः कोपः आगतः तथापि सा मौनम् उपविष्टवती, यतः तस्याः मुखे योगीश्वरेण दत्तं दिव्यं जलम् आसीत्। एवमेव कानिचन दिनानि अतीतानि। तेषां गृहे कोलाहलः एव न श्रूयते स्म। एतेन पार्श्वगृहस्थाः सर्वे सन्तोषम् अनुभवन्ति स्म। एकमासानन्तरं योगीश्वरेण दत्तं जलं समाप्तम्। अनन्तरं शान्ता योगीश्वरस्य समीपं गतवती, उक्तवती, भोः स्वामिन्, जलं सर्वं समाप्तम् अस्ति, अतः पुनः दिव्यं जलं ददातु इति। तदा योगीश्वरः मन्दहासपूर्वकम् उक्तवान्, भद्रे, मया दत्तं जलं सामान्यजलमेव। भवती यदा जलं पूरयित्वा उपविशति स्म तदा किमपि वक्तुं न शक्नोति स्म। एतेन भवत्याः पतिः अपि किमपि वक्तुं न शक्नोति स्म। यथा एकेन हस्तेन करताडनं न भवति तथा एकेन अपि कलहं कर्तुं न शक्यते। तथा एव अहं श्रेष्ठः, अहं श्रेयान् इत्यपि स्पर्धा अपि न भवति। एतेन गृहे शान्तिः भवति। योगीश्वरस्य एतद् वचनं श्रुत्वा सन्तुष्टा शान्ता गृहं प्रत्यागतवती। कथायाः अर्थं ज्ञातवन्तः किल? धन्यवादः। नमो नमः। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं संभाषणस्य अभ्यासं कुर्मः। पूर्वतन पाठे त्वा इत्यस्य अभ्यासं कृतवन्तः, तस्य पुनस्मरणं कुर्मः। अहं वाक्यद्वयं वदामि, भवन्तः एकं वाक्यं कुर्वन्तु। उदाहरणार्थं बालकः शालां गच्छति, पुस्तकं पठति। बालकः शालां गत्वा पुस्तकं पठति। ज्ञातं वा? ज्ञातम्। सः भजनं करोति, भोजनं करोति। सः भजनं कृत्वा भोजनं करोति। सज्जनः श्लोकं पठति, आहारं स्वीकरोति। सज्जनः श्लोकं पठित्वा आहारं स्वीकरोति। अहं फलं खादितवान्, जलं पीतवान्। अहं फलं खादित्वा जलं पीतवान्। सा पत्रं लिखितवती, प्रेषितवती। सा पत्रं लिखित्वा प्रेषितवती। भवान् धनं ददातु, पुस्तकं नयतु। भवान् धनं दत्त्वा पुस्तकं नयतु। वयं पठामः, लिखामः। वयं पठित्वा लिखामः। सः स्नानं करोति, भोजनं करोति। सः स्नानं कृत्वा भोजनं करोति। सः धनं ददाति, पुस्तकं स्वीकरोति। सः धनं दत्त्वा पुस्तकं स्वीकरोति। सः क्रीडति, पठति। सः क्रीडित्वा पठति। सः श्लोकं वदति, उपविशति। सः
सः श्लोकं भूत्वा उपविशति सः चित्रं पश्यति संतुष्टः भवति सः चित्रं दृष्ट्वा संतुष्टः भवति उत्तमम् इदानीं ईदृशवाक्यानाम् अभ्यासं कुर्मः यथा बालकः विद्यालयं गत्वा पुस्तकं पठित्वा गृहं आगच्छति वाक्ये त्वा द्वयम् अस्ति तादृशवाक्यं वदन्ति वा भवान् वदतु अहं स्नानं कृत्वा पूजां कृत्वा विद्यालयं गच्छामि उत्तमम् अहं मन्दिरं गत्वा नमस्कारं कृत्वा गृहम् आगच्छामि अहं क्रीडित्वा गृहं गत्वा मन्दिरं गच्छामि शिशुः पतित्वा रोदनं कृत्वा गृहम् आगच्छति उत्तमम् अहं फलं खादित्वा जलं पीत्वा फलं खादित्वा जलं पीत्वा शालां गच्छामि उत्तमम् अहम् आपणं गत्वा धनं दत्त्वा पुस्तकं स्वीकरोमि उत्तमम् माता स्नानं कृत्वा पूजां कृत्वा आहारं स्वीकरोति सः पठित्वा लिखित्वा शालां गच्छति भवती वदतु अहं चित्रमन्दिरं गत्वा चित्रं दृष्ट्वा गृहम् आगच्छामि उत्तमम् अहं सङ्गीतं श्रुत्वा ज्ञात्वा सन्तोषम् अनुभवामि उत्तमम् अहं प्रश्नं पृष्ट्वा उत्तरं ज्ञात्वा लिखामि उत्तमम् इदानीं वयं मिलित्वा एकैकं वाक्यं दीर्घं वदामः भवान् आरम्भं करोतु एकं त्वा भवति अहं गृहं गत्वा स्यूतं स्थापयित्वा उत्तमम् क्षीरं पीत्वा गृहपाठं लिखित्वा क्रीडित्वा प्रार्थनां कृत्वा पूजनं करोमि उत्तमम् इदानीम् एकं वाक्यं समाप्तम् पुनः अन्यस्य वाक्यस्य आरम्भं करोति वा अहम् उद्यानं गत्वा विहारं कृत्वा चलनचित्रं दृष्ट्वा भोजनालयं गत्वा चायं पीत्वा धनं दत्त्वा गृहं गच्छामि उत्तमम् उत्तमवाक्यं भवान् आरम्भं करोतु अन्यस्य वाक्यस्य अहं देवालयं गत्वा पुष्पम् अर्पयित्वा पूजां कृत्वा नीराजनं कृत्वा देवं नत्वा प्रसादं खादित्वा गृहम् आगच्छामि उत्तमम् उत्तमम् इदानीम् एकं नूतनम् अंशं जानीमः सन्दीपः क्रीडाङ्गणं गच्छति क्रीडति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति सन्दीपः किमर्थं क्रीडाङ्गणं गच्छति सन्दीपः क्रीडितुं क्रीडाङ्गणं गच्छति उत्तमं बालकः विद्यालयं गच्छति पठति बालकः पठितुं विद्यालयं गच्छति बालकः किमर्थं विद्यालयं गच्छति बालकः पठितुं विद्यालयं गच्छति उत्तमं पठति पठितुं क्रीडति क्रीडितुं खादति खादितुं जानाति ज्ञातुं वदति वक्तुं पिबति पातुं पिबति पातुं पिबति पातुं गच्छति गन्तुम् आगच्छति आगन्तुम् उत्तिष्ठति उत्थातुम् उत्थातुम् उत्तिष्ठति उत्थातुम् उपविशति उपातुम् उपवेष्टुम् उपविशति उपवेष्टुम् जानाति
ज्ञातुम् करोति कर्तुम् कर्तुम् करोति कर्तुम् श्रुणोति श्रोतुम् श्रुणोति श्रोतुम् वदति वक्तुम् श्रुणोति श्रोतुम् खादति खादितुम् खादति खादितुम् ददाति दातुम् दातुम् ददाति दातुम् पश्यति द्रष्टुम् पश्यति द्रष्टुम् इदानीम् अन्यविध अभ्यासं कुर्मः अहम् एकं वाक्यं वदामि यथा बालकः विद्यालयं गच्छति भवन्तः बालकः विद्यालयं गन्तुम् इच्छति इति वदन्तु ज्ञातं वा ज्ञातम् रमेशः क्रिकेट् क्रीडति रमेशः क्रिकेट् क्रीडितुम् इच्छति राघवः पठति राघवः पठितुम् इच्छति मुकेशः वदति मुकेशः वक्तुम् इच्छति लता क्रीडति लता क्रीडितुम् इच्छति वेङ्कटेशः चालयति वेङ्कटेशः चालयितुम् इच्छति महेशः चलनचित्रं पश्यति महेशः चलनचित्रं द्रष्टुम् इच्छति षण्मुखः गृहे वासं करोति षण्मुखः गृहे वासं कर्तुम् इच्छति षण्मुखः गृहे वासं कर्तुम् इच्छति वासुदेवः देहलीं गच्छति वासुदेवः देहलीं गन्तुम् इच्छति महिला आभरणं धरति महिला आभरणं धरितुम् इच्छति धर्तुम् इच्छति महिला आभरणं धर्तुम् इच्छति पुरुषः शक्तिं प्रदर्शयति पुरुषः शक्तिं प्रदर्शयितुम् इच्छति पण्डितः कथां वदति पण्डितः कथां वक्तुम् इच्छति वक्तुम् इच्छति पण्डितः कथा पण्डितः कथा वक्तुम् इच्छति गायकः गीतं गायति गायकः गानं गातुम् इच्छति।